ॐ श्रौत्रार्हन्ति जणैर्गुणैर्महर्षिभिर्हृदिवन्तोष्टूयमानोऽप्यगुणो विभ्रुविजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते सन् प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र गतपाठः द्वितीयः पाठः प्रवृत्तः। अस्मिन् पाठे तत्र आदौ तावत् तत्र अणिच् प्रकरणे अन्ते वार्तिकं यद् पठितम् ईर्ष्यते तृतीयस्य इति वाच्यं, तस्य द्विधा अर्थं पुरस्कृत्य ईर्ष्यधातोः रूपाणि तत्र उक्तानि। तत्र तृतीयस्य एकाचः इति अर्थपक्षे ईर्ष्यि शिषति इत्यादीनि रूपाणि अस्माभिः गते पाठे साधितानि। ततः अनन्तरं रुदादीनां केषाञ्चन धातूनां विशेषः रुदविदमुषग्रहिस्वविप्रच्छस्संश्च इत्यनेन सूत्रेण उक्तः। तत्र एभ्यः सन् क्त्वाच कितौ स्तः। प्रकृतसूत्रे ये रुदादयः पठिताः रुद्विदमुषग्रहिस्वविप्रच्छ षट् धातवः, तेभ्यः सन् अपि च क्त्वा यदि विधीयते तर्हि तस्य कित्वं भवति इति। अतः रुरुदिशति नाम कित्वा, सनः कित्वा लघुपदगुणः न भवति, रुरुदिशति इति रूपं भवति, रुरोदिशति इति न भवति। एतत् कित्वा भावे तु रुरोदिशति इति अनिष्टं रूपं भवति स्म। एवमेव तत्र नाम विविदिशति इति विदधातोः सन्नन्तस्य उदाहरणं, मुमुषिषति इति मुषधातोः सन्नन्तस्य च उदाहरणं दृष्टं। ततः ग्रहधातोः तत्र विशेषः दृष्टः सनि ग्रहगुहोश्च इति। ग्रहेः गुहेः उगन्ताच्च सनः इण् न स्यात् इति सूत्रस्य अर्थः दृष्टः। तत्र ग्रहिज्या वैविधिः इत्यादिना सम्प्रसारणं भवति, अपि च सनः षत्वस्य असिद्धत्वात् भष् भावोऽपि भवति, जिघृक्षति इति उदाहरणं तत्र सिद्ध्यति। इट् तु न भवति, प्रकृतसूत्रेण एव इटः निषेधः उच्यते। जिघृक्ष इति सन्नन्तस्य सर्वाणि रूपाणि अस्माभिः गते पाठे उदाहृतानि। गुहधातुः अपि सूत्रे पठितः, अत्र तस्य जुघुक्षति इति एवमेव रूपं भवति, तत् व्याख्यात्रा उक्तम्। उगन्तात् तु सनः इडभावस्य उदाहरणं बुभूषति इति दृष्टं व्याख्यायामेव, मूले तु इदन्न। ततः अन्तिमः धातुः रुदुविदमुष इति सूत्रे नैव उपान्तिमः धातुः स्वपि इति, नाम निष्वपस्वप्ने इति। तद्धातोः विषये अस्माभिः विचारः आरब्धः। तत्र उक्तं यत् वचिसपि यजादिनाङ्किति इत्यनेन लघुपदगुणः भवति, क्षन्तव्य एतेन सम्प्रसारणं भवति। किञ्च प्रकृतसूत्रेण तत्र कित्वात् नाम रुदविदमुष इत्यादिना कित्वात् सनः कित्वात् लघुपदगुणः अपि न भवति। सम्प्रसारणानन्तरं लघुपदगुणः यः प्राप्तः भवति सोऽपि न भवति, सुप् इति तथैव तिष्ठति। अस्य लटः आरभ्य रूपाणि तु अस्माभिः वक्तव्यानि सन्ति। आरम्भमात्रम् ईषदिव गतपाठे अस्माभिः अस्य धातोः कृतः। ततः गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। जिघृक्षति इति
गृहस इति स्थिते हकारादिनः परस्य सस्यषत्वं परत्वात् प्राप्तं तस्य असिद्धत्वात् हस्य ढत्वे भष्भावः ततः कत्वे कात् परस्य षत्वमिति क्रम इति भावः। गुहेः जुघुक्षतीत्युदाहार्यम् उगन्तात् बुभूषति अत्र शुकः किरीत्यनेन तु न सिद्ध्यति तत्र कितः एव निषेधात् परत्वादिडागमे इको झल् इत्यस्या प्राप्तेः। स्पष्टं चेदं शब्देन्दुशेखरे इति। सुषुप्सतीति सनः कित्वात् वचिसोऽपि इति सम्प्रसारणं लघूपधगुणाभावश्च इति एतावत्पर्यन्तः च व्याख्याभागः अस्माभिः पठितः। अयम् अस्मत्क्रमे चुरादिषु सन् प्रकरणस्य द्वितीयः पाठः प्रवृत्तः अभूत्। अधुना तावत् सन् प्रकरणस्य अस्मत्क्रमे तृतीयः पाठः आरब्धो भवति। तत्र तृतीये अस्मिन् पाठे इदानीम् अग्रे कश्चन विशेषः पठनीयः वर्तते। यद्यपि अग्रे सूत्रमस्ति प्रच्छधातुः अपि रुदविदमुषग्रहीसोऽपि प्रच्छसंश्च इत्यत्र अस्ति पठितः, अतः तत्सम्बद्धः इतोपि अन्यः विशेषः कश्चन पठनीयः वर्तते, नाम इडागमव्यवस्था पठनीया वर्तते। परन्तु ततः पूर्वं ञिष्वपधातोः सुषुप्सा इति यः सन्नन्तः धातुः सिद्धः वर्तते तस्य रूपाणि अस्माभिः वक्तव्यानि सन्ति। तत्र लटि रूपाणि भवन्ति सुषुप्सति, सुषुप्सतः, सुषुप्सन्ति, सुषुप्ससि, सुषुप्सथः, सुषुप्सथ, सुषुप्सामि, सुषुप्सावः, सुषुप्सामः। लिटि सुषुप्साञ्चकार, सुषुप्साञ्चक्रतुः, सुषुप्साञ्चक्रुः, सुषुप्साञ्चकर्थ, सुषुप्साञ्चक्रतुः, सुषुप्साञ्चक्र, सुषुप्साञ्चकार, सुषुप्साञ्चकर, सुषुप्साञ्चकृव, सुषुप्साञ्चकृम। भुविलिटि सुषुप्सां बभूव, सुषुप्सां बभूवतुः, सुषुप्सां बभूवुः, सुषुप्सां बभूविथ, सुषुप्सां बभूवथुः, सुषुप्सां बभूव, सुषुप्सां बभूव, सुषुप्सां बभूविव, सुषुप्सां बभूविम। ततः असिलिटि सुषुप्सा मास, सुषुप्सा मासतुः, सुषुप्सा मासुः, सुषुप्सा मासिथ, सुषुप्सा मासथुः, सुषुप्सा मास, सुषुप्सा मास, सुषुप्सा मासिव, सुषुप्सा मासिम। एवं खलु। ततः लुटि सुषुप्सिता, सुषुप्सितारौ, सुषुप्सितारः, सुषुप्सितासि, सुषुप्सितास्थः, सुषुप्सितास्था, सुषुप्सितास्मि, सुषुप्सितास्वः, सुषुप्सितास्मः। ततः लृटि सुषुप्सिष्यति, सुषुप्सिष्यतः, सुषुप्सिष्यथ, सुषुप्सिष्यामि, सुषुप्सिष्यावः, सुषुप्सिष्यामः। मया मध्यमपुरुषं न उक्तं खलु, मध्यमपुरुषः न उक्तः खलु, तस्यापि वदामि। सुषुप्सिष्यसि, नैव सत्यं लृट्लकारः खलु उच्यमानः अस्ति। एकक्षणं लुटि पुनः वदामि। सुषुप्सिता, सुषुप्सितारौ, सुषुप्सितारः, सुषुप्सितासि, सुषुप्सितास्थः, सुषुप्सितास्था, सुषुप्सितास्मि, सुषुप्सितास्वः, सुषुप्सितास्मः। इदानीं लृटि वदामि। सुषुप्सिष्यति, सुषुप्सिष्यतः, सुषुप्सिष्यन्ति, सुषुप्सिष्यसि, पुनः वदामि। सुषुप्सिष्यसि, सुषुप्सिष्यथः, सुषुप्सिष्यथ, सुषुप्सिष्यामि,
सुषुप्सिष्यावः सुषुप्सिष्यामः। ततः लोटि सुषुप्सतु सुषुप्सतात् सुषुप्सतां सुषुप्सन्तु। सुषुप्स सुषुप्सतात् सुषुप्सतात् सुषुप्सतं सुषुप्सत। सुषुप्साणि सुषुप्सानि सुषुप्साव सुषुप्साम। ततः लङि असुषुप्सत असुषुप्सताम् असुषुप्सतम् असुषुप्सन् असुषुप्सः असुषुप्सतम् असुषुप्सत। असुषुप्सम् असुषुप्साव असुषुप्साम। विधिलिङ्गि सुषुप्सेत् सुषुप्सेतां सुषुप्सेयुः। सुषुप्सेः सुषुप्सेतं सुषुप्सेत। सुषुप्सेयं सुषुप्सेव सुषुप्सेम। आशीलिङ्गि सुषुप्स्यात् सुषुप्स्यास्तां सुषुप्स्यासुः। सुषुप्स्याः सुषुप्स्यास्तं सुषुप्स्यास्त। सुषुप्स्यासं सुषुप्स्यास्व सुषुप्स्यास्म। लुङि असुषुप्सीत् असुषुप्सिष्टाम् असुषुप्सिषुः। असुषुप्सीः असुषुप्सिष्टम् असुषुप्सिष्टम् असुषुप्सिष्ट। असुषुप्सिषम् असुषुप्सिष्व असुषुप्सिष्म। लृङ्लकारे असुषुप्सिष्यत नैव असुषुप्सिष्यत् असुषुप्सिष्यताम् असुषुप्सिष्यन्। असुषुप्सिष्यः असुषुप्सिष्यतम् असुषुप्सिष्यत। असुषुप्सिष्यम् असुषुप्सिष्याव असुषुप्सिष्याम इति। किञ्चित् उच्चारणाय अत्र वक्रता भवति, परन्तु अभ्यासस्तु जायते सन्नन्तानाम् उच्चारणे। इति ईष्वप् इति धातोः कश्चन विशेषः अत्र भवति। इदानीं ऋदुविदमुषग्रहिसोऽपि प्रच्छि अन्तिमः धातुः भवति तत्र प्रच्छ इति। ऋदुविदमुषग्रहिसोऽपि प्रच्छः एवं खलु सूत्रस्य प्रथमं पदम्। तस्य सन्नन्ते व्यवस्था इदानीं द्रष्टव्या वर्तते। तत्र अग्रे सूत्रं वर्तते। तत्र पृच्छधातुः यः वर्तते सः अनिट् अस्ति वस्तुतः। प्रष्टा प्रष्टारो प्रष्टारः प्रक्षति प्रक्षतः प्रक्षन्ति अप्रक्षत् अप्रक्षताम् अप्रक्षन् इत्यादीनि इड्रहितानि रूपाणि अस्माभिः पूर्वं साधितानि सन्ति। प्रकृते अत्र इडागमः उच्यमानः वर्तते। तत्र प्रच्छधातोः परतः सन् भवति, तस्य इडागमः भवति। अनिट् कः अस्ति अयं धातुः तर्हि अपि, परन्तु केवलस्य अस्य एव न भवति, अन्येपि धातवः तत्र सूत्रे भवन्ति। अतः तेषां विषये अपि पठामः। प्रच्छधातोः कारणात् अत्र समग्रमिदं सूत्रं पठनीयम् एव अस्ति। सूत्रं वर्तते किरश्च पञ्चभ्यः इति। तत्र किरः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं पञ्चभ्यः इति पञ्चमी विभक्तेः बहुवचनान्ततां भजते, बहुवचनान्तम् अस्ति। एवं किल तत्र व्याख्याता कथयति किर इति पञ्चमी च इति अव्ययं पञ्चभ्यः इति तु अस्ति एव पञ्चम्यन्तं।
कथयति किरादिभ्यः इति विवक्षितं। किरः इति पञ्चम्या केवलः कृ इति धातुः एव न विवक्षितः। एते पञ्च सन्ति, एते पञ्चानाम् एतेषाम् अथवा पञ्चभ्यः एतेभ्यः यः विहितः सन् तस्य इडागमः भवतु इति वक्ष्यते अग्रे। एवं खलु? अग्रे कथयति तुदादौ कृ विक्षेपे गृ निगरणे दृङ् आदरणे धृङ् अवस्थाने प्रच्छज्ञीप्सायाम् इति स्थिताः। एते धातवः तत्र पठ्यन्ते। तदाह कृ गृ इत्यादिना। एवं खलु? मूले सूत्रार्थः द्रष्टव्यः। कृ गृ ईङ् धृङ् प्रच्छ एभ्यः सन् इट् स्यात्, नाम सनः इट् स्यात्। व्याख्याता कथयति सनः इडिति स्मीपोङ् रञ्ज्वषां सनि इत्यतः इडत्यर्तिव्ययतीनाम् इत्यतश्च तदनुवृत्तेरिति भावः। एवं खलु? इत्यस्ति विषयः। अग्रे कथयति किरति गिरत्योः इट्सनि वा इति विकल्पे अन्येषां च एकाचो द्वे प्रथमस्य इति निषेधे प्राप्ते अयमिड् विधिः शब्देन्दुशेखरे तु सनिग्रहगुहोश्च इति एकाचः इति च निषेधे प्राप्ते वचनमित्युक्तम् इति। नाम शब्देन्दुशेखरे प्रकृते अस्य वचनस्य भिन्नं प्रयोजनम् उक्तं दृश्यते इति भावः। एवं किल? पिप्रिच्छिषति इति कथयति अग्रे। नाम यद्यपि सूत्रे तत्र किरादयः ये उक्ताः, नाम बहुवचनेन किरः इति बहुवचनेन ये उक्ताः ते पञ्च यद्यपि वर्तन्ते, कृ गृ ईङ् धृङ् प्रच्छ, परन्तु तत्र प्रथमः यद्यपि कृ इति अस्ति तथापि पिपृच्छति, नाम पिपृच्छिषति इति प्रच्छधातोः उदाहरणं प्रस्तूयमानं वर्तते। एवं किल? तत्र कारणं नाम रुदविदग्रही इत्यादि सूत्रे सर्वे धातवः क्रमशः आदौ वक्तव्याः, तदनन्तरं न सर्वेषां धातूनां क्रमशः आदौ विशेषः वक्तव्यः, तदनन्तरं सूत्रान्तरस्य उदाहरणानि अत्र गृह्यमाणानि वर्तन्ते। अतः आदौ प्रच्छधातुः, तदनन्तरं सूत्रे कृ गृ इत्यादयः ये अन्ये वर्तन्ते तेषां धातूनां विषये कथयिष्यते। व्याख्याता कथयति सनः कित्वात् ग्रहिजहि इति सम्प्रसारणं। कः धातुः अस्ति मूलतः? प्रच्छ। एवं खलु? सन् तस्य कित्वं केन? रुदविदमुषग्रहीषु विपृच्छिस्संश्च इत्यनेन। अतः ग्रहिजा वैवदिवष्टि इत्यनेन सम्प्रसारणं भवति। प्रच्छ इत्यत्र ऋवर्णस्य स्थाने रेफस्य स्थाने ऋवर्णः इति सम्प्रसारणं भवति। पूर्वरूपादिकं कृत्वा पृच्छ इति जायते। तदेव पृच्छ पृच्छ स किरश्च पञ्चभेदेन इडागमोऽपि भवति। पृच्छ पृच्छ इस हलादिशेषः तत्र पृच्छ इस उरुत् अदादेशः, नाम उरुत् इत्यनेन अदादेशः सचरप्रसन् प्रवर्तते। परपृच्छ इस ततः पुनः हलादिशेषः पपृच्छ इस सन्यतः इत्वं पिपृच्छ इस पिपृच्छिस षत्वं पिपृच्छिष इति धातुः अत्र सिद्धो भवति। एवं खलु? अस्य रूपाणि वदामः। तत्र लटि पिपृच्छिषति पिपृच्छिषतः पिपृच्छिषन्ति, पिपृच्छिषसि पिपृच्छिषत्थः पिपृच्छिषत्थ, पिपृच्छिषामि पिपृच्छिषावः पिपृच्छिषामः। ततः लिटि पिपृच्छिषाञ्चकार पिपृच्छिषाञ्चक्रतुः पिपृच्छिषाञ्चक्रुः
पिपृच्छिषां चकर्थ पिपृच्छिषां चक्रथुः पिपृच्छिषां चक्र पिपृच्छिषां चकार पिपृच्छिषां चकर पिपृच्छिषां चकृव पिपृच्छिषां चकृम भुविरिटि पिपृच्छिषां बभूव पिपृच्छिषां बभूवतुः पिपृच्छिषां बभूवुः पिपृच्छिषां बभूविथ पिपृच्छिषां बभूवथुः पिपृच्छिषां बभूव पिपृच्छिषां बभूव पिपृच्छिषां बभूविव पिपृच्छिषां बभूविम आत्मनेपदे क्षन्तव्य असिलिटि पिपृच्छिषामास पिपृच्छिषामासतुः पिपृच्छिषामासुः पिपृच्छिषामासिथ पिपृच्छिषामासथुः पिपृच्छिषामास पिपृच्छिषामास पिपृच्छिषामासिव पिपृच्छिषामासिम इति इमानि रूपाणि भवन्ति। ततः अग्रे लुट्लकारः भवति पिपृच्छिषिता पिपृच्छिषितारौ पिपृच्छिषितारः पिपृच्छिषितासि पिपृच्छिषितास्थः पिपृच्छिषितास्थः पिपृच्छिषितास्मि पिपृच्छिषितास्वः पिपृच्छिषितास्मः। ततः लृटि पिपृच्छिषिष्यति पिपृच्छिषिष्यतः पिपृच्छिषिष्यन्ति पिपृच्छिषिष्यसि पिपृच्छिषिष्यथः पिपृच्छिषिष्यथः पिपृच्छिषिष्यामि पिपृच्छिषिष्यावः पिपृच्छिषिष्यामः। लोटि पिपृच्छिषतु पिपृच्छिषतात् पिपृच्छिषतां पिपृच्छिषन्तु पिपृच्छिषथाः क्षन्तव्यः पिपृच्छिष पिपृच्छिषतात् पिपृच्छिषतं पिपृच्छिषता पिपृच्छिषाणि पिपृच्छिषाव पिपृच्छिषाम लङि अपिपृच्छिषत् अपिपृच्छिषताम् अपिपृच्छिषन् अपिपृच्छिषः अपिपृच्छिषतम् अपिपृच्छिषत अपिपृच्छिषम् अपिपृच्छिषाव अपिपृच्छिषाम। ततः विधिलिङि पिपृच्छिषेत् पिपृच्छिषेतां पिपृच्छिषेयुः पिपृच्छिषेः पिपृच्छिषेतं पिपृच्छिषेत पिपृच्छिषेयं पिपृच्छिषेव पिपृच्छिषेम। ततः आशीलिङ्लकारे पिपृच्छिष्यात् पिपृच्छिष्यास्तां पिपृच्छिष्यासुः पिपृच्छिष्याः पिपृच्छिष्यास्तं पिपृच्छिष्यास्ता पिपृच्छिष्यासं पिपृच्छिष्यास्व पिपृच्छिष्यास्म। सम्यक्। ततः लुङि अपिपृच्छिषीत् अपिपृच्छिषिष्टाम् अपिपृच्छिषुः अपिपृच्छिषिषुः अपिपृच्छिषीः अपिपृच्छिषीष्ट अपिपृच्छिषीष्टम् अपिपृच्छिषीष्ट अपिपृच्छिषी नैव अपिपृच्छिषम् अपिपृच्छिषीष क्षन्तव्यः अपिपृच्छिषं नैव अपिपृच्छिषिषम् अपिपृच्छिषिष्व अपिपृच्छिषिष्म एवं खलु। लृङि अपिपृच्छिषिष्यत् अपिपृच्छिषिष्यताम् अपिपृच्छिषिष्यन् अपिपृच्छिषिष्यः अपिपृच्छिषिष्यतम् अपिपृच्छिषिष्यत अपिपृच्छिषिष्यम् अपिपृच्छिषिष्याव अपिपृच्छिषिष्याम एवं रूपाणि भवन्ति अत्र। अग्रे प्रकृतसूत्रे पठितानां धातूनामपि एकमेकम् उदाहरणं ग्रन्थकारः प्रस्तौति। कृ धातुः अस्ति खलु तत्र कथयति चिकरिषति व्याख्याता कथयति कृ धातोः सनि इति रूपम् इति वा न वा। अत्रापि इडागमः भवति। अतः तत्र इडि आगमे सति नाम इटः एवम् इटि आगमे सति प्रकृते चिकरिषा इति धातुः सिद्धः भवति।
मूलतः धातुः अत्र कृ विक्षेपे इति तौदादिकः भवति। तौदादिकः धातुः, तुदादिगणस्थः धातुः भवति। सम्यक्। प्रक्रिया पूर्वदेव अस्ति। तत् अभ्यासस्य उरदत्वादिकं तत्सर्वं भवति। अस्य लटिपरस्मैपदवशे क्षन्तव्यः, लटि रूपाणि भवन्ति। चिकरिषति, चिकरिषतः, चिकरिषन्ति, चिकरिषसि, चिकरिषत्थः, चिकरिषथः, चिकरिषामि, चिकरिषावः, चिकरिषामः। लिटि चिकरिषाञ्चकार, चिकरिषाञ्चक्रतुः, चिकरिषाञ्चक्रुः, चिकरिषाञ्चकर्थ, चिकरिषाञ्चक्रतुः, चिकरिषाञ्चक्र, चिकरिषाञ्चकार, चिकरिषाञ्चकर, चिकरिषाञ्चकृव, चिकरिषाञ्चकृम। भुविलिटि चिकरिषां बभूव, चिकरिषां बभूवतुः, चिकरिषां बभूवुः, चिकरिषां बभूव, चिकरिषां बभूविव, चिकरिषा नैव चिकरिषां बभूविथ, चिकरिषां बभूवथुः, चिकरिषां बभूव, चिकरिषां बभूव, चिकरिषां बभूविव, चिकरिषां बभूविम। ततः असि लिटि चिकरिषामास, चिकरिषामासतुः, चिकरिषामासुः, चिकरिषामासिथ, चिकरिषामासथुः, चिकरिषामास, चिकरिषामास, चिकरिषामासिव, चिकरिषामासिम। ततः लुटि परस्मैपदपक्षे चिकरिषिता, चिकरिषितारौ, चिकरिषितारः, चिकरिषितासि, चिकरिषितास्थः, चिकरिषितास्थ, चिकरिषितास्मि, चिकरिषितास्वः, चिकरिषितास्मः। ततः लृटि चिकरिषिष्यति, चिकरिषिष्यति, चिकरिषिष्यतः, चिकरिषिष्यन्ति, चिकरिष इति धातुः अस्ति खलु, मध्यमपुरुषे। चिकरिषिष्यसि, चिकरिषिष्यथः, चिकरिषिष्यथ, चिकरिषिष्यामि, चिकरिषिष्यावः, चिकरिषिष्यामः। लोटि चिकरिषतु, चिकरिषतात्, चिकरिषतां, चिकरिषन्तु। चिकरिष, चिकरिषतात्, चिकरिषत्तं, चिकरिषत, चिकरिषाणि, चिकरिषाव, चिकरिषाम। लङि अचिकरिषत्, अचिकरिषताम्, अचिकरिषन्, अचिकरिषथा नैव अचिकरिषः, अचिकरिषतम्, अचिकरिषत, अचिकरिषम्, अचिकरिषाव, अचिकरिषाम। ततः तत्र विधिलिङि चिकरिषेत्, चिकरिषेतां, चिकरिषेयुः, चिकरिषेः, चिकरिषेतं, चिकरिषेत, चिकरिषेयं, चिकरिषेव, चिकरिषेम। ततः आशीर्लिङि चिकरिष्यात्, चिकरिष्यास्तां, चिकरिष्यासुः, चिकरिष्याः, चिकरिष्यास्तं, चिकरिष्यास्तः, चिकरिष्यासं, चिकरिष्यास्व, चिकरिष्यास्म। लुङि अचिकरिषीत्, अचिकरिशिष्टाम्, अचिकरिशिशुः, अचिकरिषीः, अचिकरिशिष्टम्, अचिकरिशिष्ट, अचिकरिशिषम्, अचिकरिशिष्व, अचिकरिशिष्म। एवं खलु। अथवा अचिकरिषीत्, अचिकरिष्टाम् इति वा भवेत्। न, सम्यगेव उक्तानि, अचिकरिशिष्टाम् इत्यादीनि एव। अस्तु। आम्, इति लुङ्लकारः। तदनन्तरं लृङ्लकारः अचिकरिशिष्यत्, अचिकरिशिष्यताम्, अचिकरिशिष्यन्, अचिकरिशिष्यः, अचिकरिशिष्यतम्, अचिकरिशिष्यत, अचिकरिशिष्यम्, अचिकरिशिष्याव, अचिकरिशिष्याम। अग्रे तत्र जिगरिषति किरादिषु तत्र अग्रिमः धातुः भवति गृ इति, गृ निगरणे। एवं खलु कथयति गृ निगरणे इत्यस्मात् सनि इति रूपं। जिगलिषति कथयति अचिविभाषा इति लत्वविकल्पः इति भावः। इट् सनि वा इत्यस्य अयमपवादः कः? किरश्च पञ्चभ्यः। एवं खलु कथयति चिकरिषति, जिगरिषति इत्यत्र ऋतौ वा इति दीर्घमाशङ्क्याः। अत्र इटः दीर्घो नेष्ट इति वार्तिकमिदं वृत्तौ स्थितं, भाष्ये तु न दृश्यते। अस्तु अस्तु अस्तु। तर्हि आदौ अस्य लत्वाभावपक्षे तदनन्तरं लत्वपक्षे रूपाणि कथयामः। गृ इत्येतस्य सनि
धातोः द्वित्वम् अभ्यासकार्यादिकं सर्वम् इडागमं च कृत्वा जिगरिष इति लत्वाभावपक्षे धातुः अत्र भवति। एवं खलु अस्य लटि जिगरिषति जिगरिषतः जिगरिषन्ति जिगरिषसि जिगरिषथः जिगरिषथः जिगरिषामि जिगरिषावः जिगरिषामः लिटि जिगरिषाञ्चकार जिगरिषाञ्चक्रतुः जिगरिषाञ्चक्रुः जिगरिषाञ्चकर्थ जिगरिषाञ्चक्रतुः जिगरिषाञ्चक्र जिगरिषाञ्चकार जिगरिषाञ्चकर जिगरिषाञ्चक्रुव जिगरिषाञ्चकृम भुवि लिटि जिगरिषां बभूव जिगरिषां बभूवतुः जिगरिषां बभूवुः जिगरिषां बभूविथ जिगरिषां बभूवथुः जिगरिषां बभूव जिगरिषां बभूव जिगरिषां बभूविव जिगरिषां बभूविम। ततः असिलिटि जिगरिषामास जिगरिषामासतुः जिगरिषामासुः जिगरिषामासिथ जिगरिषामासथुः जिगरिषामास जिगरिषामास जिगरिषामासिव जिगरिषामासिम। ततः लुटि जिगरिषिता जिगरिषितारौ जिगरिषितारः जिगरिषितासि जिगरिषितास्थः जिगरिषितास्थ जिगरिषितास्मि जिगरिषितास्वः जिगरिषितास्मः लृटि जिगरिशिष्यति जिगरिशिष्यतः जिगरिशिष्यन्ति जिगरिशिष्यसि जिगरिशिष्यथः जिगरिशिष्यथ जिगरिशिष्यामि जिगरिशिष्यावः जिगरिशिष्यामः लोटि जिगरिषतु जिगरिषत्तात् जिगरिषत्तां जिगरिषन्तु जिगरिषः जिगरिषतात् जिगरिषतं जिगरिषत जिगरिषाणि जिगरिषाव जिगरिषाम। ततः लङि अजिगरिषत् अजिगरिषताम् अजिगरिषन् अजिगरिषः अजिगरिषतम् अजिगरिषत अजिगरिषम् अजिगरिषाव अजिगरिषाम। विधिलिङि जिगरिषेत् जिगरिषेतां जिगरिषेयुः जिगरिषेः जिगरिषेतं जिगरिषेत जिगरिषेयं जिगरिषेव जिगरिषेम। आशिलिङि जिगरिष्यात् जिगरिष्यास्तां जिगरिष्यासुः जिगरिष्याः जिगरिष्यास्तं जिगरिष्यास्त जिगरिष्यासं जिगरिष्यास्व जिगरिष्यास्म। ततः आम् तत्र आशिलिङीमानि खलु आम् लुङि अजिगरिषीत् अजिगरिषीष्टाम् अजिगरिषीषुः एवं खलु अजिगरिषीः अजिगरिषीष्टम् अजिगरिषीष्ट अजिगरिषिषम् अजिगरिषिष्व अजिगरिषिष्म। ततः लृङि अजिगरिशिष्यत् अजिगरिशिष्यताम् अजिगरिशिष्यन् अजिगरिशिष्यः अजिगरिशिष्यतम् अजिगरिशिष्यत अजिगरिशिष्यम् अजिगरिशिष्याव अजिगरिशिष्याम। सम्यक्। इदानीं तदेव अचिविभाषा इत्यनेन लत्वपक्षे रूपाणि कथयामः। मूले जिगिलिषति इति रूपं दत्तमस्ति। अतः लटि जिगलिषति जिगलिषतः जिगलिषन्ति जिगलिषसि जिगलिषथः जिगलिषथ जिगलिषामि जिगलिषावः जिगलिषामः। ततः लिटि जिगलिषाञ्चकार जिगलिषाञ्चक्रतुः जिगलिषाञ्चक्रुः जिगलिषाञ्चकर्थ जिगलिषाञ्चक्रतुः जिगलिषाञ्चक्र जिगलिषाञ्चक्र नैव जिगलिषाञ्चकार जिगलिषाञ्चकर जिगलिषाञ्चकृव जिगलिषाञ्चकृम चकृम भुविलिटि जिगलिषां बभूव जिगलिषां बभूवतुः जिगलिषां बभूवुः जिगलिषां बभूविथ जिगलिषां बभूवथुः जिगलिषां बभूव जिगलिषां बभूव जिगलिषां बभूविव जिगलिषां बभूविम। असिलिटि जिगलिषामास जिगलिषामासतुः जिगलिषामासुः जिगलिषामासिथ जिगलिषामासतुः जिगलिषामास जिगरिषामास जिगरिषामासिव जिगरिषामासिम। ततः लुटि जिगलिषिता जिगलिषितारौ जिगलिषितारः जिगलिषितासि जिगलिषितास्थः जिगलिषितास्थ जिगलिषितास्मि जिगलिषितास्वः जिगलिषितास्मः लृटि
जिगलिशिष्यति जिगलिशिष्यतः जिगलिशिष्यन्ति जिगलिशिष्यसि जिगलिशिष्यथः जिगलिशिष्यथः जिगलिशिष्यामि जिगलिशिष्यावः जिगलिशिष्यामः लोटि जिगलिषतु जिगलिषतात् जिगलिषतां जिगलिषन्तु जिगलिषः जिगलिषतात् नैव जिगलिष जिगलिषतात् जिगलिषत्तं जिगलिषत जिगलिषाणि जिगलिषाव जिगलिषामः लङि अजिगलिषत् अजिगलिषत् अजिगलिषताम् अजिगलिषन् अजिगलिषः अजिगलिषतम् अजिगलिषत अजिगलिषम् अजिगलिषाव अजिगलिषाम विधिलिङ्गि जिगलिषयत् जिगलिषयतां जिगलिषययुः जिगलिषयः जिगलिषयतं जिगलिषयत जिगलिषेयं जिगलिषयव जिगलिषेम आशीलिङ्गि जिगलिष्यात् जिगलिष्यास्तां जिगलिष्यासुः जिगलिष्याः जिगलिष्यास्तं जिगलिष्यास्त जिगलिष्यासं जिगलिष्यास्व जिगलिष्यास्म ततः तत्र लुङि अजिगलिषीत् अजिगलिषातां नैव अजिगलिषीत् अजिगलिशिष्टाम् अजिगलिशिशुः अजिगलिषीः अजिगलिशिष्टम् अजिगलिशिष्ट अजिगलिशिषम् अजिगलिशिष्व अजिगलिशिष्म लृङि अजिगलिशिष्यत् अजिगलिशिष्यताम् अजिगलिशिष्यन् अजिगलिशिष्यः अजिगलिशिष्यतम् अजिगलिशिष्यत अजिगलिशिष्यम् अजिगलिशिष्याव अजिगलिशिष्याम एवं खलु ततः अग्रे कथयति दिदरिषते दिधरिषते दृङो धृङश्च सनि इति रूपं पूर्वोत्सनः इति आत्मनेपदं सम्यक् अस्तु आदौ किरादिषु तत्र तृतीयः यः धातुः अस्ति दृङ् तस्य उदाहरणानि इदानीं वदामः दिदरिष इति सन्नन्तः धातुः तत्र भवति प्रकृतसूत्रेण इडागमः तत्र भवति तत्र तद् एकाचोपदेशेन दात्तात् इत्यनेन निषेधः भवति परन्तु किरश्च पञ्चभ्यः इत्यनेन इट् विधानं तत्र क्रियते अतः एवं दिदरिष इत्येतस्य लटि तद् पूर्वोत्सनः इत्यनेन आत्मनेपदे यतोहि दृङ् इति ङित्वात् आत्मनेपदत्वमेव भजते अतः सन्नन्तस्यापि आत्मनेपदत्वमेव अतः दिदरिषते दिदरिषेते दिदरिषन्ते दिदरिषसे दिदरिषेथे दिदरिषद्भे दिदरिषे दिदरिषावहे दिदरिषामहे लिटि दिदरिषाञ्चक्रे दिदरिषाञ्चक्राते दिदरिषाञ्चक्रिरे दिदरिषाञ्चक्रिषे दिदरिषाञ्चक्राथे दिदरिषाञ्चक्रिड्भे दिदरिषाञ्चक्रे दिदरिषाञ्चक्रिवहे दिदरिषाञ्चक्रिमहे ततः भूलिटि दिदरिषां बभूव दिदरिषां बभूवतुः दिदरिषां बभूवुः दिदरिषां बभूविथ दिदरिषां बभूवथुः दिदरिषां बभूव दिदरिषां बभूव दिदरिषां बभूविव दिदरिषां बभूविम असिडिटि दिदरिषामास दिदरिषामासतुः दिदरिषामासुः दिदरिषामासिथ दिदरिषामासथुः दिदरिषामास दिदरिषामास दिदरिषामासिव दिदरिषामासिम ततः लुटि दिदरिषिता दिदरिषितारौ दिदरिषितारः दिदरिषितासि दिदरिषितास्थः दिदरिषितास्था दिदरिषितास्मि दिदरिषितास्वः दिदरिषितास्मः ततः लृटि दिदरिशिष्यते दिदरिशिष्ये कथं दिदरिशिष्यते दिदरिशिष्येते दिदरिशिष्यन्ते दिदरिशिष्यसे दिदरिशिष्येथे दिदरिशिष्यद्वे दिदरिशिष्ये दिदरिशिष्यावहे दिदरिशिष्यामहे लोटि दिदरिषतां दिदरिषेतां दिदरिषन्तां दिदरिषत्थाः दिदरिषेथां दिदरिषध्वं दिदरिषे दिदरिषावहि दिदरिषामहि ततः लुङि अदिदरिषत अदिदरिषाताम् अदिदरिषत अदिदरिषथाः अदिदरिषे
अदिदरिषाथाम् अदिदरिषध्वम् अदिदरिषध्वम् अदिदरिषे अदिदरिषावहि अदिदरिषामहि। ततः विधिनी एवं तत्र लङः वक्तव्यानि खलु रूपाणि। पुनः वदामि, मया लुङ् इति मत्वा किमपि अशुद्धम् उक्तम्। अदिदरिषता अदिदरिषेताम् अदिदरिषन्त अदिदरिषथाः अदिदरिषेथाम् अदिदरिषध्वम् अदिदरिषे अदिदरिषावहि अदिदरिषामहि। सम्यक्। ततः विधिनी दिदरिषेता दिदरिषेयातां दिदरिषेरन् दिदरिषेथाः दिदरिषेयास्थां दिदरिषेढ्वम् दिदरिषेय दिदरिषेवहि दिदरिषेमहि। दिदरिषत्थाः दिदरिषेयाथाम्। तत्र विधिलिङ्गे मध्यमपुरुषस्य एकवचने दिदरिषेथाः दिदरिषेयाथां दिदरिषेध्वम् एवम् अस्तु। अग्रे आशीलिङ्गलकारः दिदरिशीशीष्ट दिदरिशीशीयास्तां दिदरिशीशीरन् दिदरिशीशीष्ठाः दिदरिशीशीयास्थां दिदरिशीशीढ्वं दिदरिशीशीय दिदरिशीशीवहि दिदरिशीशीमहि। ततः अग्रे तस्य नाम अस्य एव धातोः लुङ्लकारस्य रूपाणि वक्तव्यानि। अदिदरिशिष्ट अदिदरिशिषास्ताम् अदिदरिशिष्ट अदिदरिशिषाताम् अदिदरिशिषत अदिदरिशिष्ठाः अदिदरिशिषार्थाम् अदिदरिशीढ्वम् अदिदरिशिषि अदिदरिशिष्वहि अदिदरिशिष्महि। लृङि अदिदरिशिष्यत अदिदरिशिष्येताम् अदिदरिशिष्यन्त अदिदरिशिष्यत्थाः अदिदरिशिष्येथाम् अदिदरिशिष्यध्वम् अदिदरिशिष्ये अदिदरिशिष्यावहि अदिदरिशिष्यामहि। ततः अग्रे लोट्लकारः भवति। दिदरिषतां दिदरिषयतां दिदरिषन्तां दिदरिषस्व क्षन्तव्य लृङ्लकारं यावदपि सर्वाणि रूपाणि उक्तानि खलु अत्र। समीचीनम्। इदानीम् अग्रे दिधरिषते इति नाम अग्रे धातुः किरादिषु धृङ् इति अस्ति। तस्य दिधरिष इति सन्नन्तः धातुः भवति। तदेव धातुः इटि द्वित्वादिकं च कृत्वा अभ्यासकार्यं सर्वं कृत्वा धृङ् अनवस्थाने तुदादिगणे पठ्यते अयं धातुः। अस्य लटि रूपाणि भवन्ति। अयमपि आत्मनेपदत्वमेव भजे। नाम सन्नन्तत्वादपि आत्मनेपदत्वमेव अस्य वर्तते। कुतः? यतः प्रकृते तत्र नाम शुद्धः धातुः नाम उपदेशावस्थायामपि अयं धातुः आत्मनेपदी एव। अतः अस्तु। दिधरिषते दिधरिषेते दिधरिषन्ते दिधरिषसे दिधरिषेथे दिधरिषध्वे दिधरिषे दिधरिषावहे दिधरिषामहे। लिटि दिधरिषाञ्चक्रे दिधरिषाञ्चक्राते दिधरिषाञ्चक्रिरे दिधरिषाञ्चकृषे दिधरिषाञ्चकृड्भे दिधरिषाञ्चक्राते दिधरिषाञ्चकृड्भे दिधरिषाञ्चक्रे दिधरिषाञ्चक्रिवहे दिधरिषाञ्चक्रिमहे। ततः भूरिटि दिधरिषां बभूव दिधरिषां बभूवतुः दिधरिषां बभूवुः दिधरिषां बभूविथ दिधरिषां बभूवथुः दिधरिषां बभूव दिधरिषां बभूव दिधरिषां बभूविव दिधरिषां बभूविम। ततः असिलिटि दिधरिषामास दिधरिषामासतुः दिधरिषामासुः दिधरिषामासिथ दिधरिषामासथुः दिधरिषामास दिधरिषामास दिधरिषामासिव दिधरिषामासिम। लुटि दिधरिषिता दिधरिषितारौ दिधरिषितारः दिधरिषितास्तासे दिधरिषितासाथे दिधरिषिताध्वे दिधरिषिताहे दिधरिषितास्वहे दिधरिषितास्महे। लृटि दिधरिशिष्यते दिधरिशिष्येते दिधरिशिष्यन्ते दिधरिशिष्यसे दिधरिशिष्येथे दिधरिशिष्यध्वे दिधरिशिष्ये दिधरिशिष्यावहे दिधरिशिष्यामहे इति लृटि सम्पन्नानि। अधुना
लोटि दिधरिषतां दिधरिषयतां दिधरिषन्तां दिधरिषस्व दिधरिषयथां दिधरिषध्वं दिधरिषय दिधरिषावहि दिधरिषामहि नैव दिधरिषै दिधरिषावहै दिधरिषामहि उत्तमपुरुष आतः ऐ इति स्मर्तव्यम्। अग्रे लङ्लकारः अधिधरिष्यत् नैव अधिधरिषता अधिधरिषताम् अधिधरिषन्त अधिधरिषथाः अधिधरिषेथाम् अधिधरिषध्वम् अधिधरिषे अधिधरिषावहि अधिधरिषामहि। विधिलिङ्गे अग्रे रूपाणि भवन्ति दिधरिषेत दिधरिषेयातां दिधरिषेरन् दिधरिषेथाः दिधरिषेयास्थां दिधरिषेध्वं दिधरिषेय दिधरिषेवहि दिधरिषेमहि। ततः लृटि क्षन्तव्यम् आशीर्लिङ्गे दिधरिशीष्ट दिधरिषीयास्तां दिधरिषीरन् दिधरिशीष्ठाः दिधरिशीशीष्ट क्षन्तव्यं पुनः वदामि दिधरिशीशीष्ट दिधरिशीशीयास्तां दिधरिशीशीरन् दिधरिशीशीष्ठाः दिधरिशीशीयास्तां दिधरिशीशीध्वं दिधरिशिशीय दिधरिशिशीवहि दिधरिशिशीमहि इति आशीर्लिङ्गे। अधुना लुङि अधिधरिशीष्ट अधिधरिषीया अधिधरिशिषाताम् अधिधरिशिषता अधिधरिशिष्ठाः अधिधरिशिषाथाम् अधिधरिशिषीध्वम् अधिधरिशिशीय अधिधरिशिशीवहि अधिधरिशिष्वहि अधिधरिशिष्महि एवं रूपाणि। लृङि अधिधरिशिष्यता अधिधरिशिष्येताम् अधिधरिशिष्यन्त अधिधरिशिष्यथाः अधिधरिशिष्येथाम् अधिधरिशिष्यध्वम् अधिधरिशिष्ये अधिधरिशिष्यावहि अधिधरिशिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अधुना अग्रे कस्यचित् प्रयोगस्य साधुत्वम् अथवा असाधुत्वम् अत्र चर्च्यमानं वर्तते ग्रन्थकारेण। कथयति कथमिति नाम उदिद्धीर्षुः इति कथमित्यन्वयः मूले उक्तं खलु कथम् उद्दिधीर्षुः आपत्तिः का कथयति उद्दिधीर्षुः इति कथमित्यन्वयः किरादित्वादेव इटुप्रसङ्गात् इति भावः वा न नाम किरादित्वादेव तत्र इटुप्रसङ्गः भवति अन्यथा इटुप्रसङ्गस्तु न भवत्येव। तत्र अत्र आपत्तिः का अस्ति इति आदौ अवगन्तव्यं। पश्यन्तु अस्माभिः इडागमे सति तत्र दिधीर्ष इति सन्नन्तं रूपं वयं निर्मितवन्तः खलु दिधीर्ष। यदि इडागमः न स्यात् तर्हि नैव इडागमे सति दिधरिष इति वयं सन्नन्तधातुं साधितवन्तः। यदि इडागमः न स्यात् तर्हि दिधीर्ष इति धातुः स्यात् इति भेदः अस्ति। एवमेव यदि धृधातोः सनिपरतः इडागमः स्यात् सनः तर्हि उद्दिधीरषुः उद्दिधीरषुः नैव दिधरिष उद्दिधरिषुः किम् उद्दिधरिषुः इति रूपं भवति। अपेक्षितं किम् अस्ति उद्दिधीर्षुः। अत्र अवश्यम् अवधानं कुर्वन्तु उद्दिधरिषुः इत्यस्य उद्दिधीर्षुः इत्यस्य च भेदः अस्ति। उद्दिधरिषुः इति अनिष्टप्रयोगः अपेक्षितः तु उद्दिधीर्षुः इति सन्नन्तात् उप्रत्ययस्य उप्रत्ययान्तं प्रातिपदिकमिदं भवति। नाम
इदं तिङन्तरूपं नास्ति, सुबन्तरूपं भवति अत्र। तदेव कथयति व्याख्याता उद्दिधिर्षु इति कथमित्यन्वयः किरादित्वेन इट्प्रसङ्गादिति भावः। तर्हि तत्र समाधानमुच्यते किं बहुवादिकयोरिति मूले पश्यन्तु बहुवादिकयोः धृङ्ध्रियोः इति गृहाण कथयति धृङ् अवस्थाने धृया धारणे इत्यनयोर्बहुवादिकयोः सनि किरादित्वाभावात् नाम अनयोः तु किरादिषु अन्तर्भावः न भवति भुवादिगणे पठितयोः भावात् इडभावे अध्यनगमां सनि इति दीर्घे का स्थितिः भवति धृ स दीर्घः धृ स ऋत इद्धातोः इति इत्वे धीर् स रपरत्वे न धीर् स हरिच इति दीर्घे धीर् स धीर्ष अभ्यासकार्यादिकं द्वित्वादिकं कृत्वा धीर्ष उद्दिधीर्षा इति सन्नन्तः धातुः भवति। सम्यक् कथयति इत्यस्मात् सनाशंसभिक्षुः इत्युप्रत्यये नाम उ इति प्रत्ययः भवति अग्रे पठिष्यते उद्दिधीर्षुरिति नाम उद्दिधीर्ष उ सनः अकारः लुप्यते उद्दिधीर्षु इति मूलप्रातिपदिकम् उकारान्तं सिद्धं भवति ततः विभक्तिकार्ये कृते उद्दिधीर्षुः इति रूपं तत्र लभ्यते। उद्दिधीर्षु इति रूपं गृहाण जानीहि इति शशङ्कं प्रति उत्तरम्। अतः उद्दिधिरशुः इति न भवति एवं खलु उद्दिधिरिषुः इति न भवति अपि तु उद्दिधीर्षुः इति इड्रहितं रूपमेव भवति इति भावः एवं खलु। इति अत्र कश्चन विशेषः उच्यते। इदानीम् अग्रे तत्र सूत्रम् उच्यते इको झल् इति इकः इति पञ्चम्यन्तं भवति पञ्चमी विभक्तेः एकवचनान्तं भवति झल् इति प्रथमान्तं भवति प्रथमाविभक्तेः एकवचनान्तं भवति। प्रकृते व्याख्याता कथयति इगन्तादिति मूले सूत्रार्थः कृतः खलु इगन्तात् झलादिः सन् कित् स्यात् व्याख्याता कथयति सना आक्षिप्तधातुविशेषत्वात् तदन्तविधिरिति भावः। इगन्तात् झलादिः सन् धातुरेव भवति खलु अतः तेन सना धातुः आक्षिप्यते तद्विशेषणत्वात् तदन्तविधिः अत्र भवति येन विधिस्तदन्तस्य इति भावः। अतः अयम् अर्थः लभ्यते कः इगन्तात् सन् कित् उक्तं खलु इगन्तात् झलादिः सन् कित् स्यात् कथमयम् अर्थः लब्धः कथयति रुदविदमुषग्रहिसोऽपि पृच्छस्संश्च इत्यतः असंयोगाल्लिटुकित् इत्यतश्च तदनुवृत्तेरिति भावः। नाम रुदविदमुषग्रहिसोऽपि पृच्छस्संश्च इत्यतः सन् इत्यनुवर्तते असंयोगाल्लिटुकित् इत्यतः किदित्यनुवर्तते इति भावः। समीचीनं। ततः अग्रे अत्र कथयति नाम उदाहरणं प्रस्तूयते सूत्रार्थः कृतः खलु इगन्तात् झलादिः सन् कित् स्यात् समीचीनं। झलादिः सन् नाम झलादिः सन् कदा लप्स्यते यदा तस्य इडागमः न भविष्यति इति भावः एवं खलु। स च इडागमः सनि ग्रहगुहोश्च इत्यनेन निषिद्धः भवति अत्र ग्रहगुहे रुगन्ताच्च सन इण् न स्यात् इति कथयति बुभूषति भूधातुः सन् भू स भू स इत्यवस्थायां कित्वान्नगुणः नाम धातुः द्वित्वं भवति भूभू स अभ्यासकार्यं बुभूस कित्वान्नगुणः नाम सार्वधातुकारधातुकयोः इत्यनेन यः गुणः भवति प्राप्तः सः न भवति अन्यथा बुभोषति इति भवति स्म। अतः अत्र बुभूस इत्येव भवति षत्वं भवति बुभूष तदेव कथयति उकः परत्वान् नेट्
उकः परत्वान्नेट् नाम किमत्र स्मार्यते? सनिग्रहगुहोश्च इत्येव स्मार्यते। एवं खलु। ग्रहगृहेः उगन्ताच्च सनः इण न स्यात्। तत्सूत्रं यत् पठितं तत्र अवधानं भवतु। सनिग्रहगुहोश्च इत्यनेन सनिग्रहगुहोश्च एवं खलु सूत्रम्। एवम् अस्तु। ततः यत नाम इडागमः न भवति इति कृत्वैव खलु झलादिः सन् एषः भवति। इदानीं सन्तु झलादिरेव भवति खलु इत्येतत् तत्र इडागमः आदौ प्राप्तः भवति, तस्य निषेधः उच्यते वा न वा इति विशेषः। ततः आम् बुभूषति इत्यस्य रूपाणि वयं कथयामः। तत्र लटि बुभूषति, बुभूषतः, बुभूषन्ति, बुभूषसि, बुभूषथः, बुभूषतः, बुभूषामि, बुभूषावः, बुभूषामः। लिटि बुभूषाञ्चकार, बुभूषाञ्चक्रतुः, बुभूषाञ्चक्रुः, बुभूषाञ्चकर्थ, बुभूषाञ्चक्रतुः, बुभूषाञ्चक्र, बुभूषाञ्चकार, बुभूषाञ्चकर, बुभूषाञ्चकृ, बुभूषाञ्चकृम। भुविलिटि बुभूषां बभूव, बुभूषां बभूवतुः, बुभूषां बभूवुः, बुभूषां बभूव, बुभूषां बभूविथ, बुभूषां बभूव, बुभूषां बभूव, बुभूषां बभूविव, बुभूषां बभूविम। असिरिटि बुभूषामास, बुभूषामासतुः, बुभूषामासुः, बुभूषामासिथ, बुभूषामासतुः, बुभूषामास, बुभूषामास, बुभूषामासिव, बुभूषामासिम। लुटि बुभूषिता, बुभूषितारौ, बुभूषितारः, बुभूषितासि, बुभूषितास्तः, बुभूषितास्था, बुभूषितास्मि, बुभूषितास्वः, बुभूषितास्मः। दृटि बुभूषिष्यति, बुभूषिष्यतः, बुभूषिष्यन्ति, बुभूषिष्यसि, बुभूषिष्यथः, बुभूषिष्यथ, बुभूषिष्यामि, बुभूषिष्यावः, बुभूषिष्यामः। लोटि बुभूषतु, बुभूषतात्, बुभूषतां, बुभूषन्तु, बुभूष, बुभूषतात्, बुभूषतां, बुभूषत, बुभूषाणि, बुभूषाव, बुभूषाम। लङि अबुभूषत्, अबुभूषत्, अबुभूषताम्, अबुभूषः, अबुभूषतम्, अबुभूषत, अबुभूषम्, अबुभूषाव, अबुभूषाम। विधिः बुभूषेत्, बुभूषेतां, बुभूषेयुः, बुभूषेः, बुभूषेतं, बुभूषेत, बुभूषेयं, बुभूषेव, बुभूषेम। आशिलिङ्गि बुभूष्यात्, बुभूष्यास्तां, बुभूष्यासुः, बुभूष्याः, बुभूष्यास्तं, बुभूष्यास्त, बुभूष्यासं, बुभूष्यास्व, बुभूष्यास्म। लुङि अबुभूषीत्, अबुभूषिष्टाम्, अबुभूषिषुः, अबुभूषीः, अबुभूषिष्टम्, अबुभूषिष्ट, अबुभूषिषम्, अबुभूषिष्व, अबुभूषिष्म। लृङि अबुभूषिष्यत्, अबुभूषिष्यताम्, अबुभूषिष्यन्, अबुभूषिष्यः, अबुभूषिष्यतम्, अबुभूषिष्यत, अबुभूषिष्यम्, अबुभूषिष्याव, अबुभूषिष्याम इति इमानि अत्र रूपाणि भवन्ति। एवं खलु। एवमेव अन्ये अपि ये इगन्तः सन्ति धातवः, तेभ्यः धातुभ्यः यः सन् झलादिः सः सन् कित्वं प्राप्नोति, नाम किद्वद्भावः तस्य भवति इति भावः। एवं खलु। इदानीम् अग्रे अन्यः धातुः कश्चन इगन्तत्वेन अत्र स्वीक्रियमाणः वर्तते। दीङ् इति धातुः भवति। मीनादिमिनोति दीङाल्यपि च इत्यत्र दीङ् धातुः खलु अस्माभिः पठितः। तद्विषये अत्र अग्रे विशेषः वक्ष्यते। तद्धातुगतं विशेषं वयम् अग्रिमे पाठे एव पठिष्यामः। अद्यतनपाठः तावत् अत्रैव अस्माभिः उपसंहृतिं प्रति नीयते। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहरति पन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां
पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते सनादिप्रकरणस्य अस्य तृतीयः एषः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।